नरसिंहपुराणे सूर्याष्टोत्तरशतनामस्तोत्रम्। भरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तमीरो न मथनः शम्भुः सत्त्वष्टा मार्तण्ड आसुगः। हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शम्भुस्तिमिरनाशनः। अंशुमानं सुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापन्नः। हरिविश्वो महातेजः सर्वरत्नप्रभाकरः अंशुमालितिमिरः ऋग्यजुस्सामभावितः। प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः। यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः। अमित्रः शिवो हंसो नायकः प्रियदर्शनः। शुद्धो विरोचनः केशी सहस्रांशुः प्रतर्दनः। धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः। दुर्विज्ञेयगतिः शूरस्तेजो राशिमहार्यसः। भ्राजिष्णुज्योतिषामीशो विजिष्णु विश्वभावनः। प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः। आदित्यो विश्वदृग् यज्ञकर्ता नेता यशस्करः। विमलो वीर्यवानीशो योगज्ञो योगभावनः। अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः। धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृका। तरन्निः शाश्वतः शास्ता शास्त्रज्ञस्तपनः क्षयः। वेदगर्भो विभुवीरः शान्तः सावित्रीवल्लभः। ध्येयो विश्वेश्वरो भर्ता लोकनाथो महेश्वरः। महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः। एतोस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना। उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः। भ्रमीमारोप्य मामत्र मण्डलं मम शातय। त्वत्बुद्धिस्थं मया ज्ञातमेवमोष्णयं शमं व्रजेत्। इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विज। शान्तोष्णः सविता तस्य दुहितुः विश्वकर्मणः। संज्ञायाश्चाभवद्विप्रभानुसत्त्वष्टारमब्रवीत। त्वया यस्मात्स्तुहं वै नाम्नामष्टशतेन च। वरं वृणीष्व तस्मात् त्वं वरदोऽहं तवानघ। इत्युक्तो भानुनासोऽथ विश्वकर्मा ब्रवीदिदम्। वरदो यदि मे देव वरमेतं प्रयच्छ मे। एतस्तु नामभिर्यस त्वां नरः स्तोष्यति नित्यशः।
तस्य पापक्षयं देव कुरु भक्तस्य भास्कर। तेनैव मुक्तो दिनकृत तथेऽपि त्वष्टारमुक्त्वा वीररां भास्करः। संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य। भरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः। सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तमीरो न मथनः शम्भुः सत्त्वष्टा मार्तण्ड आसुगः। हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शम्भुस्तिमिरनाशनः। अंशुमानं सुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापन्नः। हरिविश्वो महातेजः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः। प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः। यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः। अमित्रः शिवो हंसो नायकः प्रियदर्शनः। शुद्धो विरोचनः केशी सहस्रांशुः प्रतर्दनः। धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः। दुर्विज्ञेयगतिः शूरस्तेजो राशिमहार्यसः। भ्राजिष्णुज्योतिषामीशो विजिष्णु विश्वभावनः। प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः। आदित्यो विश्वदृग् यज्ञकर्ता नेता यशस्करः। विमलो वीर्यवानीशो योगज्ञो योगभावनः। अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः। धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृका। तरन्निः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः। वेदगर्भो विभुवीरः शान्तः सावित्रीवल्लभः। ध्येयो विश्वेश्वरो भर्ता लोकनाथो महेश्वरः। महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः। एतोस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना। उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः। भ्रमीमारोप्य मामत्र मण्डलं मम शातय। त्वत्बुद्धिस्थं मया ज्ञातमेवमोष्णयं शमं व्रजेत्। इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विज। शान्तोष्णः सविता तस्य दुहितु विश्वकर्मणः। संज्ञायाश्चाभवद्विप्रभानुसत्त्वष्टारमब्रवीत। त्वया यस्मात् स्तोऽहं वै नाम्नामष्टशतेन च। वरं वृणीष्व तस्मात् त्वं वरदोऽहं तवानघ।
इत्युक्तो भानुनासोऽथ विश्वकर्मा ब्रवीदिदम् वरदो यदि मे देव वरमेतं प्रयच्छ मे एतस्तु नामभिर्यस त्वां नरस्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्कर तेनैव मुक्तो दिनकृता तथेऽपि त्वष्टारमुक्त्वा वीररां भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तमीरो न मथनः शम्भु सत्त्वष्टा मार्तण्ड आसुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानं सुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापन्नः हरिविश्वो महातेजः सर्वरत्नप्रभाकरः अंशुमालितिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतर्दनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिमहार्यसः भ्राजिष्णुज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग यज्ञकर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृका तरन्निः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुवीरः शान्तः सावित्रीवल्लभः ध्येयो विश्वेश्वरो भर्ता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः एतोस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामत्र मण्डलं मम शातय त्वत्बुद्धिस्थं मया ज्ञातमेवमोष्णयं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विज शान्तोष्णः सविता तस्य दुहितुः विश्वकर्मणः
संज्ञायाश्चाभवद्विप्रभानुसत्त्वष्टारं ब्रवीत त्वया यस्मात् स्तोऽहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वं वरदोऽहं तवानघ इत्युक्तो भानुनासोऽथ विश्वकर्मा ब्रवीदिदम् वरदो यदि मे देव वरमेतं प्रयच्छ मे एतस्तु नामभिर्यसत्त्वां नरस्तोष्यति नित्यसः तस्य पापक्षयं देव कुरु भक्तस्य भास्कर तेनैव मुक्तो दिनकृत तथेऽपि त्वष्टारमुक्त्वा वीररां भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तमीरो न मथनः शम्भु सत्त्वष्टा आसुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानं सुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापन्नः हरिविश्वो महातेजः सर्वरत्नप्रभाकरः अंशुमालीतिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतर्दनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिमहार्यसः भ्राजिष्णुज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग् यज्ञकर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृका तरन्निः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुवीरः शान्तः सावित्रीवल्लभः ध्येयो विश्वेश्वरो भर्ता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः एतोस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः भ्रमीमारोप्य मामत्र मण्डलं मम शातय
त्वत्बुद्धिस्थं मया ज्ञातमेवमोष्णयं शमं व्रजेत् इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विज शान्तोष्णः सविता तस्य दुहितु विश्वकर्मणः संज्ञायाश्चाभवद्विप्रभानुसत्त्वष्टारं ब्रवीत त्वया यस्मात्स्तुहं वै नाम्नामष्टशतेन च वरं वृणीष्व तस्मात् त्वं वरदोऽहं तवानघ इत्युक्तो भानुना सोऽथ विश्वकर्मा ब्रवीदिदम् वरदो यदि मे देव वरमेतं प्रयच्छ मे एतस्तु नामभिर्यसत्त्वां नरस्तोष्यति नित्यशः तस्य पापक्षयं देव कुरु भक्तस्य भास्कर तेनैव मुक्तो दिनकृता तथेऽपि त्वष्टारमुक्त्वा वीररां भास्करः संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य भरद्वाजुवाच यः स्तुतो नामभिस्तेन सविता विश्वकर्मणा तान्यहं श्रोतुमिच्छामि वद सूत विवस्वतः सूत उवाच तानि मे शृणु नामानि यः स्तुतो विश्वकर्मणा सविता तानि वक्ष्यामि सर्वपापहराणि ते आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् तमीरो न मथनः शम्भु सत्त्वष्टा मार्तण्ड आसुगः हिरण्यगर्भः कपिलस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शम्भुस्तिमिरनाशनः अंशुमानं सुमाली च तमोघ्नस्तेजसां निधिः आतपी मण्डली मृत्युः कपिलः सर्वतापन्नः हरिविश्वो महातेजः सर्वरत्नप्रभाकरः अंशुमालितिमिरः ऋग्यजुस्सामभावितः प्राणाविष्करणो मित्रः सुप्रदीपो मनोजवः यज्ञेशो गोपतिः श्रीमान् भूतज्ञः क्लेशनाशनः अमित्रः शिवो हंसो नायकः प्रियदर्शनः शुद्धो विरोचनः केशी सहस्रांशुः प्रतर्दनः धर्मरश्मिः पतङ्गश्च विशालो विश्वसंस्तुतः दुर्विज्ञेयगतिः शूरस्तेजो राशिमहार्यसः भ्राजिष्णुज्योतिषामीशो विजिष्णु विश्वभावनः प्रभविष्णुः प्रकाशात्मा ज्ञानराशिः प्रभाकरः आदित्यो विश्वदृग यज्ञकर्ता नेता यशस्करः विमलो वीर्यवानीशो योगज्ञो योगभावनः अमृतात्मा शिवो नित्यो वरेण्यो वरदः प्रभुः धनदः प्राणदः श्रेष्ठः कामदः कामरूपधृका तरन्निः शाश्वतः शास्ता शास्त्रज्ञस्तपनः शयः वेदगर्भो विभुवीरः शान्तः सावित्रीवल्लभः ध्येयो विश्वेश्वरो भर्ता लोकनाथो महेश्वरः महेन्द्रो वरुणो धाता विष्णुरग्निदिवाकरः
एतोस्तु नामभिः सूर्यः स्तुतस्तेन महात्मना। उवाच विश्वकर्माणं प्रसन्नो भगवान् रविः। भ्रमीमारोप्य मामत्र मण्डलं मम शातय। त्वत्बुद्धिस्थं मया ज्ञातमेवमोष्णयं शमं व्रजेत्। इत्युक्तो विश्वकर्मा च तथा स कृतवान् द्विज। शान्तोष्णः सविता तस्य दुहितुः विश्वकर्मणः। संज्ञायाश्चाभवद्विप्रभानुसत्त्वष्टारमब्रवीत। त्वया यस्मात्स्तुहं वै नाम्नामष्टशतेन च। वरं वृणीष्व तस्मात् त्वं वरदोऽहं तवानघ। इत्युक्तो भानुनासोऽथ विश्वकर्मा ब्रवीदिदम्। वरदो यदि मे देव वरमेतं प्रयच्छ मे। एतोस्तु नामभिर्यस्त्वां नरः स्तुष्यति नित्यशः। तस्य पापक्षयं देव कुरु भक्तस्य भास्कर। तेनैव मुक्तो दिनकृता तथेऽपि त्वष्टारमुक्त्वा वीररां भास्करः। संज्ञां विशङ्कां रविमण्डलस्थितां कृत्वा जगामाथ रविं प्रसाद्य। इति नरसिंहपुराण श्री सूर्याष्टोत्तर शतनामावली स्तोत्रम संपूर्णम्।